ఓం శ్రీ సుబ్రహ్మణ్యేశ్వర స్వామి నేనమ సుబ్రహ్మణ్యేశ్వర స్వామి యొక్క ఈ స్తోత్రం పఠించడం వల్ల ఎటువంటి కార్యమైనా విజయవంతమవుతుంది అష్ట కష్టాలు పడుతున్న వారు తప్పనిసరిగా పఠించవలసిన అష్టకం అంతేకాకుండా ఈ అష్టకాన్ని పఠించడం వల్ల శారీరకంగా మానసికంగా బలం చేకూరుతాయి శత్రునాశనం జరుగుతుంది భక్తి శ్రద్ధలతో ఈ అష్టకాన్ని పఠించిన వారికి స్వామి అనుగ్రహం తప్పకుండా కలుగుతుంది शरण्य शर्वतनयः शेर्वाणी प्रियनन्दनः शरकाननसम्भूतः शेवरीशमुकः शमः शङ्करः शरणत्राता शशाङ्कामुकुटोज्ज्वलः शर्मद शरकार्मुकहीतिभृत् शक्तिधारी शक्तिकरः शतकोट्यर्कपाटलः शमदः शतरुद्रस्तः शतमन्मतविग्रहः रणघ्रणीरक्षणक्षुद्राक्षोभलविमर्दनः रहस्यज्ञो रतिकरो रक्तचन्दनलीपनः रत्नधारी रत्नभूषो रत्नकुण्डलमण्डितः रत्ताम्बरो रम्यमुखो रविचन्द्राग्निलोचनः रमाकलत्रजामाता रहस्यो रघुपूजितः रसकोणान्तरालस्तो रजोमूर्तिरतिप्रदः वसुदो वटुरूपश्च वसन्ता ऋतुपूजितः वलवैरीसुतानातो वनजाक्षो वराकृतिः वक्रतुण्डानुजो वत्सो वरदाभयहस्तकः वत्सलो वर्षकारश्च वसिष्ठादिप्रिपूजितः वणिग्रूपो वरेण्यश्च वर्णाश्रमविधायकः वरदो वज्रभृद्वन्द्वो वन्दारुजनवत्सलः नकाररूपो नलिनो नकारायुतमन्त्रकः नकारवर्णनिलयो नन्दनो नन्दिवन्दितः नटेशपुत्रो नम्रा वृन्नाक्षत्रग्रहनायकः नगाग्रनिलयो नम्यो नमद्भक्तफलप्रदः नवनागो नगहरो नवग्रहसुवन्दितः नव्यो नमस्कारास्तुतिप्रियः भद्रप्रदश्च भगवन् भवारण्यदवानलः भवोद्भवो भद्रमूर्तिर्भक्तिसदासुरमण्डलः भयापहो भर्गरूपो भक्ताभीष्टफलप्रदः भक्तिगम्यो भक्तनिधिर् भयक्लेशाविमोचनः भरतागमसुप्रीतो भक्तो भक्तातिभञ्जनः भयकृद्भरताराध्यो भरत्वाजारुषिस्तुतः वरुणो वरुणाराध्यो वलारादिमुखस्तुतः वज्रशक्त्यायुधोपेतो वरो वक्षस्तलोज्ज्वलः वस्तुरूपो वशित्येयो वलित्रयविराजितः वक्त्रालको वलयधृत् वचो रूपो वचनदो वचोतीता चरित्रकः వరదో వస్య ఫలదో వల్లి దేవీ మనోహరీ శ్రీ సుబ్రహ్మణ్య షడాక్షర స్తోత్ర శతనామ స్తోత్రం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి